इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका निधिः तिवारी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् भारत अमेरिका देशौ आतंकवादं विरुध्य संघर्षे सुदृढतया उपस्थितौ स्तः। थाईलैण्ड देशे आयोज्यमानं संवाद इत्यभिनामधेयकं कार्यक्रमं दृश्य संवाद माध्यमेन सम्बोधयन् श्रीमोदी प्रोक्तवान् यत् भारतस्य एक्ट ईस्ट नीतिः थाईलैण्डस्य एक्ट वेस्ट नीतिः च परस्पर पूरके स्तः। भारतस्य समग्र मूल्य सूचकाङ्के आधारिता मुद्रास्फीतिः जनवरी मासे 2.31% यावत् स्थापिता। नवदशोत्तर 2000 जाते पुलवामा आक्रमणे दिवंगतान् सैनिकान् अद्य राष्ट्रं स्मरति। अपि च क्रिकेट क्रीडायां महिला प्रीमियर लीग इत्येतस्याः प्रतिस्पर्धायाः तृतीयं संस्करणम् अद्य समारभते। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् भारत अमेरिका देशौ आतंकवादं विरुध्य संघर्षे सुदृढतया उपस्थितौ स्तः। सीमापारम् आतंकवादं समापयितुं सहमतौ अपि जातौ। अद्य वाशिंगटन डीसी नगरे व्हाइट हाउस इत्यत्र अमेरिकीय राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यमुना साकं द्विपक्षीय वार्तायाः पश्चादेव संयुक्त वार्ताहर सम्मेलने प्रधानमन्त्रिणा वक्तव्यमिदं प्रकाशितम्। आतंकवाद के खिलाफ लड़ाई में भारत और अमेरिका दृढ़ता से साथ खड़े रहे। हम सहमत हैं कि सीमा पार आतंकवाद के उन्मूलन के लिए ठोस कार्रवाई आवश्यक है और मैं राष्ट्रपति जी का आभारी हूं। उन्होंने 2008 के जिसने भारत में नरसंहार किया उस मुजरिम को अब भारत के हवाले करने का निर्णय किया है। भारत की अदालतें उचित कार्यवाही करेंगी। श्रीमोदिना अग्रे निगदितं यत् भारत अमेरिका राष्ट्रे 21 शताब्द्याम् एकस्यै रक्षा सहभागितायै एकस्मिन् नवीने 10-वर्षीये प्रारूपे हस्ताक्षरस्य घोषणां कृतवती। प्रारूपमिदं 35-2000 प्रचलिष्यति, यस्योद्देश्यम् उभयोः देशयोर्मध्ये रक्षासम्बन्धानां प्रबलीकरणमिति विद्यते। भारत अमेरिका देशौ अतोऽपि 30-2000 यावत् द्विपक्षीयं व्यापारं द्विगुणं कृत्वा $500 बिलियन मितं यावत् कर्तुं निर्णयं निर्णीतवन्तौ। सञ्जातोपवेशने अमेरिकीय राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यमुना सबूदीरितं यत् भारत अमेरिका देशौ बृहत्तमेषु व्यावसायिक मार्गेषु अन्यतमौ स्तः। असौ अमेरिकादेशतः भारतदेशाय तैल प्राकृतिकवातीयेन्धनस्य प्रमुखापूर्तिकरणस्य उद्देश्येन एकस्य महत्वपूर्णस्य सन्धिपत्रस्यापि घोषणां कृतवान्। अत्रावधौ विदेश सचिवः विक्रम मिस्री इत्येषः सूचितवान् यत् भारतम् अस्य वर्षस्य समाप्तौ क्वाड शिखर सम्मेलनस्य आतिथ्यं विधास्यति। एतदर्थं प्रधानमन्त्री नरेन्द्र मोदी डोनाल्ड ट्रम्प इत्येतस्मै निमन्त्रणमपि प्रदत्तवान्। प्रधानमन्त्री नरेन्द्र मोदी प्रोक्तवान् यत् भारत थाईलैण्ड देशयोर्मध्ये 200 वर्षाधिकाः सुदृढ सांस्कृतिक सम्बद्धाः वर्तन्ते। थाईलैण्ड देशे आयोज्यमानं संवाद इति कार्यक्रमं दृश्य संवाद माध्यमेन सम्बोधयन् श्रीमोदी प्रोक्तवान् यत् भारतस्य एक्ट ईस्ट नीतिः थाईलैण्ड देशस्य एक्ट वेस्ट नीतिः परस्पर पूरके स्तः, याभ्यां परस्पर प्रगतिः समृद्धिः च वर्ध्यते। असौ अग्रे प्रोक्तवान् यत् एतत् एशियायाः पारस्परिकीनां दार्शनिकाध्यात्मिक परम्पराणाम् एकं सुन्दरम् उद्धरणं वर्तते। प्रधानमन्त्रिणा प्रोक्तं यत् अनेन सम्मेलनेन प्रकाश्यते यत् एशियायाः शताब्दीसमयः न केवलम् आर्थिक मूल्यानाम् अपितु सामाजिक मूल्यानां विषये अपि वर्तते। श्रीमोदी सबलं प्रोक्तवान् यत् भगवतः बुद्धस्य शिक्षाः शान्तिपूर्णस्य प्रगतिशीलस्य च युगस्य निर्माणे विश्वस्य मार्गदर्शनं कर्तुं शक्नुवन्ति। सः प्रोक्तवान् यत् संघर्षैः अद्य जनाः राष्ट्राणि च अतिक्राम्य प्रकृत्या सह द्वन्द्वः विधीयते। प्रधानमन्त्रिणा कथितं यत् अनेन पर्यावरणं संकटापन्नं सञ्जातं यदस्माकं विश्वाय हानिकारकं वर्तते।
प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ च न्यूज़ ऑन AIR इति चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। सम्प्रति महाकुम्भ सम्बद्धाः वार्ताः श्रूयन्ताम्। प्रैष्य विभागः प्रयागराजे प्रचल्यमाने महाकुम्भमेलापके श्रद्धालुभ्यः विशिष्टाः सेवाः प्रददाति। मेलकक्षेत्रे स्थापितेषु शिबिरेषु आधारप्रपत्रस्य नवीनीकरणम्, अन्येषां च प्रपत्राणाम् अद्यतनीयकरण सदृशाः सेवाः तत्र समुपलभ्यन्ते। इतः पूर्वं सञ्चारमन्त्री ज्योतिरादित्य एम सिन्धियाः महाकुम्भे तिस्रः स्मारक प्रैष्य चीटिकाः सम्प्रसारितवान्। अनेन प्रयागराजस्य अरैलघट्टे प्रैष्यचीटिकानाम् अनावरणं कृतम्। एतासु प्रैष्यचीटिकासु त्रिवेण्याः तीर्थस्थानस्य त्रीणि प्रमुखानि स्थलानि यथा महर्षि भारद्वाजाश्रमः, स्नानम्, अक्षयवटं च समङ्कितानि। ऐतिहासिकानि वृत्तानि संस्मरणानि www.epostoffice.gov.in इत्यत्र समुपलब्धानि वर्तन्ते। भारतस्य समग्र मूल्य सूचकाङ्के आधारिता मुद्रास्फीतिः जनवरी मासे 2.31% यावत् स्थगिता। वाणिज्योद्योग मन्त्रालयेन प्रदत्त दत्तांशानुसारि गतवर्षे दिसम्बर मासे इदं हि वार्षिकाधारे 2.37% यावत् आसीत्। प्राथमिक वस्तुभिः सम्बद्धं वार्षिकं मुद्रास्फीतिमानम् अपचीय जनवरी मासे 4.69% समागतम्। अपरत्र दिसम्बर मासे इदं हि 6.02% यावत् आसीत्। केन्द्रीयोपभोक्तृ संरक्षण प्राधिकरणेन CCPA इत्यनेन IIT JEE इत्येतस्याः परीक्षायाः परिणामस्य प्रसंगे भ्रामक विज्ञापनस्य प्रसारणे IITN संस्थायाः प्रशिक्षण केन्द्र प्राइवेट लिमिटेड इत्येतस्यै संस्थायै 3 लक्षरूप्यकाणां दण्डः आरोपितः। उपभोक्तृ कार्यमन्त्रालयेन सूचितं यत् उपभोक्तृ संरक्षणाधिनियमस्य उपबन्धानाम् उल्लङ्घनं कुर्वतां वस्तूनां वा सेवानां वा किमपि असत्यम् अथवा भ्रामकं विज्ञापनं न भवेदिति सुनिश्चितं कर्तुं निर्णयः विहितः। CCPA इति साम्प्रतं यावत् भ्रामक विज्ञापनानां प्रसारणाय विभिन्नेभ्यः अनुशिक्षण संस्थानेभ्यः 46 व्यपदेशान् प्रदत्तवान्। प्राधिकरणेन अनेन 24 अनुशिक्षण संस्थानेषु 7 लक्षाधिकरूप्यकाणाम् अर्थदण्डः प्रसारितः। अपि च भ्रामक विज्ञापनानि समापयितुमपि आदेशः प्रदत्तः। राष्ट्रपति पदासीना द्रौपदी मुर्मुः अद्य कर्णाटकस्य यात्रायामस्ति। मुर्मु वर्यया बेंगलुरू नगरे आर्ट ऑफ लिविंग इत्यनेन आयोजितस्य 10मान्ताराष्ट्रिय महिला सम्मेलनस्य उद्घाटनसत्रे भागः भजितः। अस्मिन् अवसरे राष्ट्रपति वर्यया प्रोक्तं यत् प्रौद्योगिक प्रत्ययाः वर्तमान युगे अस्माभिः मानवीय मूल्यानाम् अक्षुण्णता सुनिश्चेतव्या। केन्द्रीय गृहमन्त्री अमित शाहः अद्य महाराष्ट्रस्य मुख्यमन्त्रिणा देवेन्द्र फडणवीस इत्यनेन सह राज्ये नवीनापराधिक विधीनां कार्यान्वयनस्य समीक्षायै एकस्य उपवेशनस्य अध्यक्षतां कृतवान्। एते नूतनाः आपराधिक विधिनियमाः भारतीय न्याय संहिता, भारतीय नागरिक सुरक्षा संहिता, भारतीय साक्ष्य अधिनियमः च सन्ति। नवदशोत्तर-2000तमाब्दे जाते पुलवामा आक्रमणे दिवंगतान् सैनिकान् अद्य राष्ट्रं स्मरति। अयं दिवसः जम्मू कश्मीरस्य राज्यस्य पुलवामा जनपदे भीषणाक्रमणे CRPF इत्यारक्षिबलस्य हुतात्मनां 40 सैनिकानां संस्मरणे आक्रमणस्य 6 वर्षत्वेन आचर्यते। महिला प्रीमियर लीग इत्येतस्याः प्रतिस्पर्धायाः तृतीयं संस्करणम् अद्य समारभते। इति वार्ताः।